द्वितीयस्कन्धः अतः पञ्चमोऽध्यायः फिफ्थ चैप्टर रागं माण्डु। नारद उवाच देवदेवा नमो नमस्तेऽस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम् यद्रूपं यद् अधिष्ठानं यदस्पृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद्भवान् वेद भूतभव्यभवत्प्रभुः करामलकमद्विश्वं विज्ञानावसितं तव यद्विज्ञानः यदाधारः यत्परस्त्वं यदात्मकः एकसृजसि भूतानि भूतैरेव आत्ममायया आत्मन् भावयसे तानि न पराभावयन् स्वयम् आत्मशक्तिम् अवष्टभ्य ऊर्णनाभिरिवाक्लमः नाहं वेद परं ह्यस्मिन् परं न समं विभो नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः स भवानाचरद्घोरं यत्तपस्सु समाहितः तेन खेदयसेन स्वं पराशङ्कां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यथैवेदम् अहं बुद्ध्येऽनुशासितः ब्रह्म उवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितम् यदहं चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं तव चित्तच्छापि तामां प्रब्रवीषि भोः अविज्ञाय परं मत्त एतावत् त्वं यदाहि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहम् यथार्को अग्निर्यथा सोमः यतर्क्षग्रहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्य स्थातुमीक्षापते मुया विमोहिता विकर्तन्ते ममाहम् इति दुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मण्येन चान्योऽर्थोऽस्ति तत्त्वतः नारायण परा वेदा देवा नारायणाङ्गजाः नारायण परा लोका नारायण परा मखाः नारायण परो योगो नारायण परं तपः नारायण परं ज्ञानं नारायण परा गतिः तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजाविशिष्टोऽहम् ईक्षयैवाभिचोदितः सत्त्वं रजस्तमैति निर्गुणस्य गुणाश्रयः स्थितस्सर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः स एष भगवान् लिङ्गैः त्रिभिरेभिरदोक्षजः स्वलक्षितगतिर्ब्रह्मण्य सर्वेषा मम च ईश्वरः कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन्यदृच्छया प्राप्तं विबुभूषुरुपाददे कालाद्गुणव्यतिकरः परिणाम स्वभावतः कर्मणो जन्म महतः पुरुषारिष्टदात् अभूत महतस्तु विकुर्वाणात् रजः सत्त्वोपबृंहितात् तमप्रधानत्वम् अभवत् द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तः विकुर्वन् समभूत्रिदा वैकारिकः तैजसश्च तामसश्चेति यद्भिदा द्रव्यशक्तिक्रियाशक्तिः ज्ञानशक्तिरिति प्रभो तामसाद् अपि भूतादेः विकुर्वाणादभून्नवः तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टुदिश्ययोः नभसोत विकुर्वाणात् अभूत् स्पर्शगुणोऽनिलः परान्वया शब्दवांश्च प्राण ओजस्सहो बलम् वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपद्यते तेजो वै रूपवत् स्पर्श शब्दवत् तेजसैस्तविकुर्वाणात् आसीदम्बोरसात्मकम् रूपवत् स्पर्शवच्चाम्बो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणात् अम्बसो गन्धवानभूत परान्वयात् स्पर्श शब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिग्वार्तार्क प्रचेतोष्वी वह्नीन्द्रोपेन्द्रमित्रकाः तैजसा तु विकुर्वाणात् आदिन्द्रियाणि दशा भवन् ज्ञानशक्ति क्रियाशक्तिः बुद्धिः प्राणश्च तैजसौ
श्रोत्रं त्वद्घ्राणदृग्जिह्वा वाग्दोर्मेढ्राग्रिपायवः यदैते सिंहदा भावा भूतेन्द्रियमनोगुणाः यदा यतन निर्माणेन शेकुर्ब्रह्मवित्तम तदा संहत्य च अन्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वम् उपादाय च उभयं ससृजुर्यतः वर्षभोगसहस्रान्ते दण्डमुदकेशयम् कालकर्म स्वभावस्तु जीवो जीवम् अजीवयत् स एव पुरुषस्तस्मात् अण्डं निर्भित्य निर्गतः सहस्रोर्वङ्ग्रिवाः वक्षः सहस्रान् अनशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जगनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य भागवः पूर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रो व्यजायत भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभितः हृदास्वल्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकस्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां च अतलं क्षिप्तं ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्पाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलत इति लोकमयः पुमान् भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोककल्पितो मूर्ध्ना इत्येव लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पंचमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ भगवान की जय।